पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलम् भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वम् द्रुहिणहरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरलामन्दहसिते शिरीषाभाचित्ते दृषदुपलशोभाकुचतटे भृशं तन्वी मध्ये ऋतुरुरसिजारोह विषये जगत्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयो सपर्यामर्यादा तरलकरणानामसुलभा तथा हेते नीताः शतमखमुखाः सिद्धिमतुलाम् तव द्वारोपान्तः स्थितिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा
महादेवं हित्वा तव सति सती नाम चरमे तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीयाकापित्वं दुरधिगमनिः सीममहिमा महामायाविश्वं भ्रमयसि परब्रह्म महिषि कदा काले माता कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्यामूकानाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रतेः पातिव्रत्यम् शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यम् रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो पलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् भूमौ स्खलितपादानाम् भूमिरेवावलम्बनम् त्वयि जातापराधानाम् त्वमेव शरणं शिवे ॐ तत्सत्।